मम ऐश्वर्याय मम पद्माय मम पद्मस्य हरे महागणपति मूर्तये नमः। गणानां द्वा गणपतिं नमामहे कविं कवीनां ज्येष्ठराजं ब्रह्मणां ब्राह्मणस्पद आनशृण्वनोदभिषीतसाधनं हरिद्राबिम्बे सिंहासनं समर्पयामि। महागणपतये नमः। ॐ गणाध्यक्षाय नमः। உடனே ஆற்றுல இப்போ அங்கே கர்நாடகாவில் மழை பெய்யறதுனால கொஞ்சம் தண்ணி திறந்து விட்ருக்காங்க. அதனால் ஆறில் ஃபுல்லாக தண்ணி. ஹேரம்பாய நமः। ஓம் லம்போதராய நமः। ஓம் ஸ்கந்தபூர்வஜாய நமः। ஓம் ஹரித்ராமங்கல மகாகணபதயே நமः। நானாவித. ஹலோ மக்களே, வணக்கம். Welcome to my channel. நான் உங்கள் ஆதித்தன். நீங்கள் பார்த்து கொண்டிருப்பது மிட்வே லைஃப் ஸ்டைலுடைய சேனல். இன்றைக்கி எங்கே வந்திருக்கிறோன்னா, காவேரிப்பட்டினம் தென்பெண்ணை ஆற்றங்கரை ஓரத்தில் அமர்ந்திருக்கும் ஸ்ரீ பஞ்சமுகி ஆஞ்சநேயர் ஸ்ரீ வீராஞ்சநேயர் திருக்கோயிலில் எழுந்தருளியுள்ள ஸ்ரீ சொர்ணகிருஷ்ண பைரவருடைய தேய்பிரை அஷ்டமி யாகம் வேள்வியெல்லாம் செய்ய போகிறாங்க. ரொம்ப சிறப்பாக, ரொம்ப சக்தி வாய்ந்த அம்மன், நல்லா சிறப்பாக செய்கிறாங்க. ஒவ்வொருக்கும் சிறப்பு ஆராதனை அப்புறம் யாகம்லாம் வளர்க்குறாங்க. ரொம்ப சிறப்பாக செய்கிறாங்க. மிளகுலாம் போட்டு அந்த யாகத்தில் பைரவருக்கு மிளகு போட்டு யாகத்தில் போட்டு யாகம் வளர்க்குறது, மூலிகை பொருட்கள் எல்லா விதமான வஸ்துக்களும் போட்டு இது பண்ணுறாங்க. ரொம்ப சக்தி வாய்ந்தது. தேய்பிரை அஷ்டமிக்கு இங்கே சொர்ணகிருஷ்ண பைரவருக்கு ரொம்ப சிறப்பாக செய்கிறாங்க. சிறப்பு அலங்காரம், அபிஷேகம், பஞ்சதீப ஆராதனை, அன்னதானங்கள்லாம் செய்கிறாங்க. நீங்களும் முடிஞ்சால் இந்த கோயிலுக்கு வந்து இது பண்ணுங்கள். அதே மாதிரி இந்த கோயிலில் கொஞ்சம் நாளைக்கு முன்னால் மழை காற்று அடித்ததுனால மேலே கூரைகள்லாம் பிஞ்சு போயிடுச்சு, ரொம்ப டேமேஜ் ஆகிடுச்சு. இயற்கை சீற்றத்தை யாராலும் தடுக்க முடியாது. அதனால் பக்தர்கள்லாம் நம்ம எல்லாம் ஒன்றா சேர்ந்து ஏதாவது கொஞ்சம் செய்யணும்னு பிளான் பண்ணியிருக்காங்க. அதனால் உங்களால் இயன்றது பொருளோ பணமோ ஏதோ கொஞ்சமாக கொஞ்சமாக கொடுத்தீங்கன்னா கூட செஞ்சுருவாங்க. ஒரு ஸ்ரீதராயர் ரொம்ப கஷ்டப்பட்டு இந்த கோயில் உருவாக்கியிருக்கிறார். அவருக்கு ஹெல்ப் பண்ணாக்க நல்ல பகவான் நமக்கு துணை நிற்பார். இந்த பகவான் இங்கே வந்து சொன்ன எல்லா கோயிலும் இருக்குது. உள்ளூர் ஆஞ்சநேயர் இருக்கார், சாய்பாபா இருக்கார், பைரவர் இருக்கார், அது மாதிரி நரசிம்மர் இருக்கார், வராகியம்மன் இருக்காங்க, விநாயகர், நாகதேவதைகள்லாம் இருக்கிறாங்க. எல்லோரும் நாகங்கள்லாம் இருக்குது. ரொம்ப சிறப்பாக, ரொம்ப அம்சமாக இருக்குது. தென்பெண்ணை ஆட்டக்காரர் ரொம்ப அம்சமாக இருக்கும். அதனால் ஒரு முறை வந்து இந்த கோயிலுக்கு விசிட் பண்ணுங்கள். கடவுளுடைய அருளை பெற்று செல்லுங்கள். அவ்வளோதான் மக்களை, வேறு ஒன்றும் இல்லை. கடைசி வரைக்கும் வீடியோ பாருங்கள். முதல் முறை பார்க்குறவங்க பெல் ஐக்கான் பட்டன் ப்ரெஸ் பண்ணி சப்ஸ்கிரைப் பண்ணிக்கோங்க. லைக் பண்ணுங்கள், கண்டிப்பாக ஷேர் பண்ணுங்கள். நன்றி, வணக்கம். வாங்க வீடியோக்குள்ளார போகலாம். Okay, bye. हस्तयोः समर्पयामि, मुखे आचमनीयं समर्पयामि, गन्धादिशुद्धोदकस्नानं समर्पयामि, स्नानानन्तरमाचमनीयं समर्पयामि। महागणपतये नमः। वस्त्रार्थं यज्ञोपवीतार्थम् आभरणार्थमलङ्करणार्थम् अक्षतां समर्पयामि। महागणपतये नमः। दिव्यपरिमलगन्धां धारयामि। गन्धस्य परहरिद्राकुङ्कुमसिन्दूरं समर्पयामि। पुष्पमालिकां समर्पयामि। पुष्पैः सम्पूजयामि। उपकरणसिद्ध्यर्थं पूजाद्रव्यसिद्ध्यर्थं सिद्ध्यर्थवर्णावाहनादि स्वस्ति पुण्यावाचनपूजान्तम् अद्य करिष्ये। सर्वे जनाः सुखिनो भवन्तु, लोकाः समस्ताः सुखिनो भवन्तु, लोकक्षेमात् सदा सिद्ध्यन्तु। करुणाय नमः। सकलारास्मिन् महागणपति यथास्थानं दीक्षापयामि। वर्णकुम्भे ॐ वर्णकुम्भे आवाहनादि अर्घजलेन हस्तेन सम्प्रोक्ष्य कपथेन अवगुण्ठ्य मूले नमत्रं आधारशब्दये नमः। करुणाय नमः। स्थापयामि सर्वोपचारं समर्पयामि। स्वामिं प्रवचनाथ यावत् पूजावासनकं तावत्तं प्रतिभावेन कलशेऽस्मिन् सन्निधिं कुरु। कलशेन वरुणाय नमः। रत्नसिंहासनं समर्पयामि। वरुणाय नमः। पादयोः पाद्यं, हस्तयोः अर्घ्यं, मुखे आचमनीयं, शुद्धोदकस्नानं, स्नानानन्तरमाचमनीयं समर्पयामि। वरुणाय नमः। वस्त्रार्थं यज्ञोपवीतार्थम् आभरणार्थमलङ्करणार्थम् अक्षतां समर्पयामि। वरुणाय नमः। दीपं दर्शयामि। महाकदलीपं महानिवेदिं निवेदयामि। निवेदनानन्तरात्मन्यभाग्यं समर्पयामि। भूदीपलसमायुक्तं नागवल्लीकलयुक्तं कर्पूरसंयुक्तं ताम्बूलं परिगच्छतां। जम्बहाय विद्महे वासहस्ताय धीमहि तन्नो वरुणः प्रचोदयात्। वरुणाय नमः। दीपं दर्शयामि। विधानान्तरात्मन्यं समर्पयामि। देवानां माध्यं तामुदीर्चां देवानां माध्यं तामूर्ध्वायां देवानां माध्यं तां भूर्भुवस्वरों भूर्भुवस्वरों भूर्भुवस्वरों। मुहूर्त्याद्य ब्रह्मणः द्वितीयपरार्धश्वराः कल्पे वैवस्वन्मन्त्रे अष्टाविंशतमे कलियुगे प्रथमे पादे जम्बूद्वीपे भारतवर्षे प्रवखण्डे मेरोः दक्षिणे पार्श्वे सकाब्दिस्मर्तमाने व्यवहारे प्रभवादीनां क्षमस्थैर्यधैर्यभयायुहारोग्यैश्वर्याणां रामभक्तवीर आञ्जनेयस्वामी आलयस्य सकलकैङ्कर्यकर्तॄणां भक्तमहाजनानां शिवकुटुम्बानाम् इष्टकाम्यार्थसिद्ध्यर्थम् आरोग्यदासिद्ध्यनाम दारिद्र्यविद्वेषणाय महाभैरवाय नमः। श्रीं क्रीं ऐं स्वाहा। स्वर्णाक्षभैरवं ध्यायामि। भैरवाय विद्महे हरिहरब्रह्मात्मिकाय धीमहि कामकुष्ठाभ्य नमः। क्रीं दर्शनीभ्य नमः। क्रों क्षमाभ्य नमः। आमनामिकाभ्य नमः। क्रीं वैष्टिकाभ्य नमः। क्रों करतलकलवृक्षाभ्यां नमः। हृदयाय नमः। क्रीं सरसे स्वाहा। क्रों शिखाय वषट् आमकोजाय हुं क्रीं नेत्रप्रयाय वषट् क्रों अस्त्राय वषट् भूर्भुवस्वरोमिति मुक्तः ध्यानं दत्ताम्बोधि स्नानं समर्पयामि। स्नानानन्तरम् आचमनीयं समर्पयामि। वस्त्रात् यज्ञोपवीतात् आभरणात् समाकरणात् रक्षतां समर्पयामि। दिव्यपरिमळ गन्धां धारयामि। गन्धद्वारा द्वादशान् ईश्वरीयं सर्वभूतानां तां योगक्रियं गन्धं समर्पयामि। षड्दिनं नमः। आवाहनादि स्नानार्थोदारां दाय गन्धपुष्प अक्षतां कृत्वा सकल आराधनैः सुवर्जितं ॐ भैरव मनोहरम् आग्नेयं सर्वदेवानां धूपोऽयं प्रतिगच्छतां ॐ भैरवाय विद्महे हरिहरब्रह्मात्मिकाय धीमहि तन्नो स्वर्णाकृष्णभैरवः प्रचोदयात्। सर्वस्याद्ये सर्वप्रभृत्ये सर्वमेव तेनाः सर्वं धयति स्वर्णाभिहासमेव स्वर्णाकृष्णभैरवमूर्तये नमः। दीपं कर्पूरनीराजनं दर्शयामि। नीराजनाराधनं समर्पयामि। भैरवपुष्पान् रक्षां धारयामि। प्रार्थनां समर्पयामि। नमः वायवे नमः कुबेराय नमः ईशानाय नमः ये ब्रह्मणे नमः विष्णवे नमः अग्नये नमः आत्मने नमः सर्वे तत् आहुतिं कृत्वा विश्वानराय विद्महे लालिताय धीमहि तन्निष्ठिं पिङ्गलां पद्ममालिनीं चन्द्रामृण्मीं लक्ष्मीं जातवेदो महावः तां महावहजातवेदो लक्ष्मीमन्मकामिनीः यस्यामिरण्यं प्रबोधं गावो धास्ते स्वाहा निध्येयं पुरुषाणहं महादेवी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ जातवेदशेषनरामसोमराजी यतो निदः दिवेदः शापरिषदन्तदुर्गाणविश्वानादेव शृण्वन् दर्शादग्निः तामग्निवर्णां प्रसादन्तिं वैरोचनीं कर्मबले सुदुष्टाः दुर्गां देवीं चरणमहं प्रपद्ये सुतरशितरसे नमः। अग्ने कुम्भारयानव्योऽस्मान् स्वस्ति परिस्पृद्धानि स्वाहा मोक्षवृद्धे बहुलानुवर्षैववातोकायनया यजुंयोः विश्वानि नो विद्वेषणाय महाभैरवाय नमः। श्रीं क्रीं ऐं स्वाहा स्वाहा। ॐ ऐं क्रीं श्रीं ऐं श्रीं आपदुद्धारणाय रां ह्रीं ह्रूं अजामलवद्याय लोकेश्वराय स्वर्णाष्टभैरवाय मम दारिद्र्यविद्वेषणाय महाभैरवाय। ॐ ऐं क्रीं श्रीं ऐं श्रीं आपदुद्धारणाय रां ह्रीं ह्रूं अजामलवद्याय लोकेश्वराय स्वर्णाष्टभैरवाय मम दारिद्र्यविद्वेषणाय महाभैरवाय नमः। श्रीं क्रीं ऐं स्वाहा स्वाहा। ॐ ऐं क्रीं श्रीं ऐं श्रीं आपदुद्धारणाय रां ह्रीं ह्रूं अजामलवद्याय लोकेश्वराय स्वर्णाष्टभैरवाय मम दारिद्र्यविद्वेषणाय महाभैरवाय नमः। श्रीं क्रीं श्रीं क्रीं ह्रीं स्वाहा स्वाहा। ॐ ऐं क्रीं श्रीं ऐं श्रीं आपदुद्धारणाय रां ह्रीं ह्रूं अजामलवद्याय लोकेश्वराय स्वर्णाष्टभैरवाय मम दारिद्र्य स्वाहा नमो महाभैरवाय नमः। श्रीं क्रीं ऐं स्वाहा स्वाहा। ॐ ऐं क्रीं श्रीं ऐं श्रीं आपदुद्धारणाय रां ह्रीं ह्रूं अजामलवद्याय लोकेश्वराय स्वर्णाष्टभैरवाय मम दारिद्र्य विद्वेषणाय श्रीं क्रीं ऐं स्वाहा स्वाहा। ॐ ऐं क्रीं श्रीं ऐं श्रीं आपदुद्धारणाय रां ह्रीं ह्रूं अजामलवद्याय लोकेश्वराय स्वर्णाष्टभैरवाय मम दारिद्र्य। ॐ ऐं क्रीं श्रीं ऐं श्रीं आपदुद्धारणाय रां ह्रीं ह्रूं अजामलवद्याय लोकेश्वराय स्वर्णाष्टभैरवाय मम दारिद्र्य विद्वेषणाय महाभैरवाय नमः। श्रीं क्रीं ऐं स्वाहा स्वाहा। ॐ ऐं क्रीं श्रीं ऐं श्रीं आपदुद्धारणाय रां ह्रीं ह्रूं अजामलवद्याय लोकेश्वराय स्वर्णाष्टभैरवाय मम दारिद्र्य विद्वेषणाय महाभैरवाय नमः। श्रीं क्रीं ऐं स्वाहा स्वाहा। ॐ ऐं क्रीं श्रीं ऐं श्रीं आपदुद्धारणाय रां ह्रीं ह्रूं अजामलवद्याय लोकेश्वराय स्वर्णाकृष्णभैरवाय मम दारिद्र्य विद्वेषणाय महाभैरवाय नमः। श्रीं क्रीं ऐं स्वाहा स्वाहा। ॐ ऐं क्रीं श्रीं ऐं श्रीं आपदुद्धारणाय रां ह्रीं ह्रूं अजामलवद्याय लोकेश्वराय स्वर्णाकृष्णभैरवाय मम दारिद्र्य विद्वेषणाय महाभैरवाय नमः। श्रीं क्रीं ऐं स्वाहा स्वाहा। ॐ ऐं क्रीं श्रीं ऐं श्रीं आपदुद्धारणाय रां ह्रीं ह्रूं अजामलवद्याय लोकेश्वराय स्वर्णाकृष्णभैरवाय मम दारिद्र्य विद्वेषणाय महाभैरवाय नमः। श्रीं क्रीं ऐं स्वाहा। स्वाहा। ओम ऐं ह्रीं श्रीं ऐं श्रीं आपदुद्धारणाय राम ह्रीं ह्रूं अजामलभुजाय लोकेश्वराय स्वर्णाकृष्णभैरवाय मम दारिद्र्यविद्वेषणाय महाभैरवाय नमः श्रीं ह्रीं ऐं स्वाहा स्वाहा। ओम ऐं ह्रीं श्रीं ऐं श्रीं आपदुद्धारणाय राम ह्रीं ह्रूं अजामलभुजाय लोकेश्वराय स्वर्णाकृष्णभैरवाय महाभैरवाय नमः श्रीं ह्रीं ऐं स्वाहा स्वाहा। ओम ऐं ह्रीं श्रीं ऐं श्रीं आपदुद्धारणाय राम ह्रीं ह्रूं अजामलभुजाय लोकेश्वराय स्वर्णाकृष्णभैरवाय मम दारिद्र्यविद्वेषणाय महाभैरवाय नमः श्रीं ह्रीं ऐं स्वाहा स्वाहा। ओम ऐं ह्रीं श्रीं ऐं श्रीं आपदुद्धारणाय राम ह्रीं ह्रूं अजामलभुजाय लोकेश्वराय स्वर्णाकृष्णभैरवाय मम दारिद्र्यविद्वेषणाय महाभैरवाय नमः श्रीं ह्रीं ऐं स्वाहा स्वाहा। ओम ऐं ह्रीं श्रीं ऐं श्रीं आपदुद्धारणाय राम ह्रीं ह्रूं अजामलभुजाय लोकेश्वराय स्वर्णाकृष्णभैरवाय। ओम ऐं ह्रीं श्रीं ऐं श्रीं आपदुद्धारणाय राम ह्रीं ह्रूं अजामलभुजाय लोकेश्वराय स्वर्णाकृष्णभैरवाय मम दारिद्र्यविद्वेषणाय महाभैरवाय नमः श्रीं ह्रीं धारणाय राम ह्रीं ह्रूं अजामलभुजाय लोकेश्वराय स्वर्णाकृष्णभैरवाय मम दारिद्र्यविद्वेषणाय महाभैरवाय नमः श्रीं ह्रीं ऐं स्वाहा स्वाहा। ओम ऐं ह्रीं श्रीं ऐं श्रीं आपदुद्धारणाय राम ह्रीं ह्रूं अजामलभुजाय लोकेश्वराय स्वर्णाकृष्णभैरवाय मम दारिद्र्यविद्वेषणाय महाभैरवाय नमः श्रीं ह्रीं ऐं स्वाहा स्वाहा। ओम ऐं ह्रीं श्रीं ऐं श्रीं आपदुद्धारणाय राम ह्रीं ह्रूं अजामलभुजाय लोकेश्वराय स्वर्णाकृष्णभैरवाय मम दारिद्र्यविद्वेषणाय महाभैरवाय नमः श्रीं ह्रीं ऐं स्वाहा स्वाहा। ओम ऐं ह्रीं श्रीं ऐं श्रीं आपदुद्धारणाय राम ह्रीं ह्रूं अजामलभुजाय लोकेश्वराय स्वर्णाकृष्णभैरवाय मम दारिद्र्यविद्वेषणाय महाभैरवाय अजामलभुजाय लोकेश्वराय स्वर्णाकृष्णभैरवाय मम दारिद्र्यविद्वेषणाय महाभैरवाय नमः श्रीं ह्रीं ऐं स्वाहा स्वाहा। ओम ऐं ह्रीं श्रीं ऐं श्रीं आपदुद्धारणाय राम ह्रीं ह्रूं अजामलभुजाय लोकेश्वराय दारिद्र्यविद्वेषणाय महाभैरवाय नमः श्रीं ह्रीं ऐं स्वाहा स्वाहा। ओम ऐं ह्रीं श्रीं ऐं श्रीं आपदुद्धारणाय राम ह्रीं ह्रूं अजामलभुजाय लोकेश्वराय स्वर्णाकृष्णभैरवाय मम दारिद्र्यविद्वेषणाय महाभैरवाय नमः श्रीं ह्रीं ऐं स्वाहा स्वाहा। ओम ऐं ह्रीं श्रीं ऐं श्रीं आपदुद्धारणाय राम ह्रीं ह्रूं अजामलभुजाय लोकेश्वराय स्वर्णाकृष्णभैरवाय मम दारिद्र्यविद्वेषणाय महाभैरवाय नमः श्रीं ह्रीं ऐं स्वाहा स्वाहा। ओम ऐं ह्रीं श्रीं ऐं श्रीं आपदुद्धारणाय राम ह्रीं ह्रूं अजामलभुजाय लोकेश्वराय स्वर्णाकृष्णभैरवाय मम दारिद्र्यविद्वेषणाय महाभैरवाय नमः श्रीं ह्रीं ऐं स्वाहा स्वाहा। ओम ऐं ह्रीं श्रीं ऐं श्रीं आपदुद्धारणाय राम ह्रीं ह्रूं अजामलभुजाय लोकेश्वराय स्वर्णाकृष्णभैरवाय मम दारिद्र्यविद्वेषणाय महाभैरवाय नमः श्रीं ह्रीं ऐं स्वाहा स्वाहा। ओम ऐं ह्रीं श्रीं ऐं श्रीं आपदुद्धारणाय राम ह्रीं ह्रूं अजामलभुजाय लोकेश्वराय स्वर्णाकृष्णभैरवाय मम दारिद्र्यविद्वेषणाय महाभैरवाय नमः श्रीं ह्रीं ऐं स्वाहा स्वाहा। ओम ऐं ह्रीं श्रीं ऐं श्रीं आपदुद्धारणाय राम ह्रीं ह्रूं अजामलभुजाय लोकेश्वराय स्वर्णाकृष्णभैरवाय मम दारिद्र्यविद्वेषणाय महाभैरवाय नमः श्रीं ह्रीं ऐं स्वाहा स्वाहा। ओम ऐं ह्रीं श्रीं ऐं श्रीं आपदुद्धारणाय राम ह्रीं ह्रूं अजामलभुजाय लोकेश्वराय स्वर्णाकृष्णभैरवाय मम दारिद्र्यविद्वेषणाय महाभैरवाय नमः श्रीं ह्रीं ऐं स्वाहा स्वाहा। ओम ऐं ह्रीं श्रीं ऐं श्रीं आपदुद्धारणाय राम ह्रीं ह्रूं अजामलभुजाय लोकेश्वराय स्वर्णाकृष्णभैरवाय मम शिवाय धीमहि तन्नो स्वर्णाकृष्णभैरव प्रचोदयाय स्वाहा स्वाहा। ओम भैरवाय विद्महे हरिहर ब्रह्मात्मिकाय धीमहि तन्नो स्वर्णाकृष्णभैरव प्रचोदयाय स्वाहा। ओम भैरवाय विद्महे हरिहर ब्रह्मात्मिकाय धीमहि तन्नो स्वर्णाकृष्णभैरव प्रचोदयाय स्वाहा। ओम भैरवाय विद्महे हरिहर ब्रह्मात्मिकाय धीमहि तन्नो स्वर्णाकृष्णभैरव प्रचोदयाय स्वाहा। ओम भैरवाय विद्महे हरिहर ब्रह्मात्मिकाय धीमहि तन्नो स्वर्णाकृष्णभैरव प्रचोदयाय स्वाहा। ओम भैरवाय विद्महे हरिहर ब्रह्मात्मिकाय धीमहि तन्नो स्वर्णाकृष्णभैरव प्रचोदयाय स्वाहा। ओम भैरवाय विद्महे हरिहर ब्रह्मात्मिकाय धीमहि तन्नो स्वर्णाकृष्णभैरव प्रचोदयाय स्वाहा। ओम तन्नो स्वर्णाकृष्णभैरव प्रचोदयाय स्वाहा। ओम भैरवाय विद्महे हरिहर ब्रह्मात्मिकाय धीमहि तन्नो स्वर्णाकृष्णभैरव प्रचोदयाय स्वाहा। ओम भैरवाय विद्महे हरिहर ब्रह्मात्मिकाय धीमहि तन्नो स्वर्णाकृष्णभैरव प्रचोदयाय स्वाहा। ओम भैरवाय विद्महे हरिहर ब्रह्मात्मिकाय धीमहि तन्नो स्वर्णाकृष्णभैरव प्रचोदयाय स्वाहा। ओम भैरवाय विद्महे हरिहर ब्रह्मात्मिकाय धीमहि भैरवाय विद्महे हरिहर ब्रह्मात्मिकाय धीमहि तन्नो स्वर्णाकृष्णभैरव प्रचोदयाय स्वाहा। हरिहर ब्रह्मात्मिकाय धीमहि तन्नो स्वर्णाकृष्णभैरव प्रचोदयाय स्वाहा। ओम भैरवाय विद्महे हरिहर ब्रह्मात्मिकाय धीमहि तन्नो स्वर्णाकृष्णभैरव प्रचोदयाय स्वाहा। ओम भैरवाय विद्महे हरिहर ब्रह्मात्मिकाय धीमहि तन्नो स्वर्णाकृष्णभैरव प्रचोदयाय स्वाहा। भैरवाय स्वाहा। स्वर्णाम्बिका समेत स्वर्णाकृष्णभैरवाय स्वाहा। स्वर्णाम्बिका समेत स्वर्णाकृष्णभैरवाय स्वाहा स्वर्णाम्बिका समेत स्वर्णाकृष्णभैरवाय स्वाहा स्वर्णाम्बिका समेत स्वर्णाकृष्णभैरवाय स्वाहा स्वर्णाम्बिका समेत स्वर्णाकृष्णभैरवाय स्वाहा स्वर्णाम्बिका समेत स्वर्णाकृष्णभैरव स्वामिने स्वाहा स्वर्णाम्बिका समेत स्वर्णाकृष्णभैरवमूर्तये अष्टमावरणभैरवाय स्वाहा आवाहनादि समस्त भैरवमूर्तये स्वाहा भैरवाय नमः स्थायोनामतये नमो नमो नजरवे परिचरायारण्यानामतये नमो नमो श्रीगाभ्यो विगान्तभ्योमुष्णधामतये नमो नमो शिवभ्योऽन्तरन्तप्रकन्तानामतये नमो नमो पुष्णीशमे गिरिजराय कुञ्जानामतये नमो नमो विषुमुभ्योऽतन्वादिभ्यस्तवो नमो नमः आधन्वानेभ्यः प्रतिदानेभ्यस्तवो नमो नमः यस्सभ्यो सुगभ्यस्तवो नमो नमो सभ्यो इत्यर्थवो नमो नमः शीनेभ्यः शयानेभ्यस्तवो नमो नमो सभ्यो जागृतवो नमो नमोऽस्तु अमुष्येषु गङ्गोदरपुष्पक्षेत्रे यस्वाहा महेषु चन्द्रपुष्यायं मे अस्तु भवान् मे भवतः अयं मे स्वदेशे सुदासमस्ताः एते सकस्राणि बम्बाधमत्योच्चाय हन्तवे तान् यज्ञसमायया सर्वान् मनजामहे मृत्यवे स्वाहा ॐ नमो भगवते रुद्राय स्तवे मृत्युर्मे बाधि प्राणानां ग्रन्थसर्वरुद्रामां शान्तकः देनान्नेनाध्यायस्व नमो रुद्राय स्तवे मृत्युर्मे बाधि ॐ शां शां शान्तिः अग्ने नमः। ॐ पूर्णावधिं रुक्तमं दिशोति सर्वं वै पूर्णावधिः सर्वमेवाप्नोति ततो वै पूर्णावधिः सर्वादिष्टप्रतिष्ठितयज्ञये स्वर्णाक्षभैरवाये ॐ स्वाहा पूर्णात्मूर्तये स्वाहा पूर्णात्मूर्तये तन्नमे पूर्णात्मं कृत्वा तन्समे मयत्समे प्रियंसमे रामत्समे रामत्समे सोमसत्समे भद्रंसमे श्रेयस्समे वसत्समे सत्समे रहत्समे हिरण्यंसमे कवितासमे कर्तासमे हेमत्समे प्रयुक्तमे विष्णुसमे महत्समे संयुक्तमे यात्रंसमे सूत्समे प्रसूत्समे क्षीरंसमे लयत्समे रदंसमे विष्मंसमे महामयंसमे विवादुत्समे दीर्घायुष्मन्तमे नेत्रन्तमे वदन्तमे शिवन्तमे शैवन्तमे भूतासमे भिन्नन्तमे ॐ शां शां शान्तिः ॐ भूर्भुवस्सः महागुरुमाग्राहयामि ॐ भूर्भुवस्सः अमृतो अमृतस्वरूपिणि अमृतं स्नापय स्नापय स्वाहा तदैपुरं यदत् अमृतम् अमृतोदानं महानगे निवेदयामि निवेदनादातुण्यभाग्यं समर्पयामि भूमिप्रथमायुक्तं नागवल्लीकलयुक्तं कर्पूरमधुरसंयुक्तं ताम्बूलं प्रतिरक्षां दक्षिणाताम्बूलं समर्पयामि मध्यमध्ये पाणिं समर्पयामि सर्वोपचारान् समर्पयामि ॐ हिरण्यभात्रं मदोषाणिः एकदा ब्रह्मणपहरति एकदैव समानः आयुः तेषो ददाति दीपं दर्शयामि सर्वोपचारान् समर्पयामि। दक्षिणेन्द्राय नमः ईश्वराय नमः परिदेवताभ्याय नमः मध्याग्नये नमः ॐ अतिदेमन्य स्वाहा ॐ अतिदेमन्य स्वाहा हनुमदेमन्य स्वाहा सरस्वदेमन्य स्वाहा देवस्वैरप्रासवी अग्नये नमः आकृतिरूपेण सपरिवारदेवताभ्याय नमः। देवाः दान धर्माय धर्मान्याः द्रभुवे चाव्याहन्य देवाः आकृतिरूपेण सपरिवारदेवताभ्याय नमः पूर्वेष्मिन् शरणं कुम्भेन आवाहनादि आगत्य समस्तदेवताभ्याय नमः स्वामी भवति भावेन अतिरूपेण कुम्भे अग्नये नमः मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुदासना यद्विदितं मया देव परिपूर्णं ददस्तु मे कायेन वाचा मनसेन्द्रियेव बुद्ध्या भावा प्रकृते स्वभावात् करोमि यस्य ते सकलं परस्मै श्रीमन्नारायणायेति समर्पयामि। अग्नये नमः पुनराहमनाय च कलशेन सदैव देवताभ्यां नमः। ॐ प्रथमावरणदेवताभ्यां नमः, द्वितीयावरणदेवताभ्यां, तृतीयावरणदेवताभ्यां नमः, अष्टामदेवाभ्याम सप्तमादेवाभ्याम अष्टमावर्णदेवताभ्याय नमः। कलशे सपरिवारदेवताभ्याय नमः। पञ्चादिकं सकल आराधनं सुवर्चितं धूपदीप आत्मार्थमहानिवेद्यं समर्पयामि। कर्पूरनीराजनं गरिह नमो भजं देहि श्रवणाय विद्महे तमे कामः कामकामाय। आनन्दकर्पूरनीराजनं करिष्यामि। ब्रह्मात्महाय धीमहि तन्नो वल्लभ प्रचोदयात्। ॐ वल्लभ। पूर्वोक्तसङ्कल्पप्रधारेण भक्तमहाजनानां शिवकुटुम्बानाम् इष्टकाम्यार्थसिद्ध्यर्थम् आरोग्यदासिद्ध्यर्थं श्रीस्वर्णाभ्यात्मेक स्वर्णाकृष्णभैरवस्वामिनः परिपूर्ण अनुग्रहप्रसादसिद्ध्यर्थं राजद्वारे सर्व आनुकूल्यताप्रसिद्ध्यर्थं दीर्घसुमङ्गल्याप्राप्त्यर्थम् आदित्यादीनां नवानां ग्रहाणाम् आनुकूल्यताप्रसिद्ध्यर्थं समस्तशत्रुबाधा दृष्टिबाधा निवारणार्थं सकलमङ्गलप्राप्तसिद्ध्यर्थम् अस्मिन् दिने अनुष्ठीयमान श्री स्वर्णाकृष्णभैरवस्वामिनः अष्टमी दिन जपहोम पूजान्तं भक्तमहाजनानां मनसङ्कल्पप्रहारेण सकलकार्ये जयाय नमः। ॐ क्षेत्राय नमः। ॐ क्षेत्रबालाय नमः। ॐ क्षेत्रज्ञाय नमः। ॐ क्षत्रियाय नमः। ॐ वीरजाय नमः। श्मशानवासिने नमः। ॐ मांसवासिने नमः। ॐ सर्पराशये नमः। ॐ समक्रान्तकृते नमः। ॐ रक्तभयाय नमः। ॐ भानभयाय नमः। ॐ सिद्धिदाय नमः। ॐ सिद्धाय नमः। ॐ सिद्धसेविताय नमः। ॐ कङ्कालाय नमः। ॐ कालशमनाय नमः। ॐ कालाय नमः। ॐ कष्टाय नमः। ॐ धनवे नमः। ॐ कवये नमः। ॐ त्रिनेत्रे नमः। ॐ नेत्रे नमः। ॐ पिङ्गलोचनाय नमः। ॐ शोलभाणये नमः। ॐ खड्गभाणये नमः। ॐ कङ्कालिने नमः। ॐ धूम्रलोचनाय नमः। ॐ अभिरवे नमः। ॐ भैरवाय नमः। ॐ नागाय नमः। ॐ बोधमयाय नमः। ॐ योगिनां पतये नमः। कपालाय नमः ओं कपालपते नमः ओं कालाय नमः ओं कपालमालिने नमः ओं कमनीयाय नमः ओं कालनिधये नमः ओं त्रिलोचनाय नमः ओं ज्वलनेत्राय नमः ओं त्रिशिखिने नमः ओं त्रिशोलाकाय नमः ओं त्रिनेत्रतनयाय नमः ओं दिव्याय नमः ओं शान्ताय नमः ओं सन्दजनप्रियाय नमः ओं वडगाय नमः ओं वडवेशाय नमः ओं गड्वाङ्गभरतहराय नमः ओं भूतादक्षाय नमः ओं पशुपतये नमः ओं वीक्षिताय नमः ओं परिहारकाय नमः ओं दुर्गाय नमः ओं दिगम्बराय नमः ओं शूराय नमः ओं हिरण्याय नमः ओं माण्डलोचनाय नमः ओं प्रशान्ताय नमः ओं शान्तिदाय नमः ओं सिद्धाय नमः ओं शङ्कराय नमः ओं पर्यन्तवासाय नमः ओं अष्टमूर्ते महारूपाय नमः स्थूलसूक्ष्मपराय नमः दुर्गस्वरूपाय नमः शरण्याय नमः मुरमण्ये नमः पराशक्त्यै नमः तिरुस्थूलडमरकथायै नमः दुःखादियै नमः समस्तैश्वर्यनायकाय नमः वरणायकाय नमः चण्डिकाय नमः अम्बिकाय नमः सुषमागण्ये नमः देव्यै नमः दुर्गायै नमः त्रिभुवनेश्वर्यै नमः यशोदाकृपसम्भूताय नमः नारायणवरप्रियाय नमः नन्दगोपकुलजाताय नमः मङ्गल्याय नमः कुलवर्तिन्यै नमः कंसपुत्रवरण्यै नमः अडविदुर्गाय नमः सागरीरक्षकाय नमः सर्वाभीष्टफलप्रदायै नमः काल्यै नमः महाकाल्यै नमः शिरप्रियाय नमः वसुप्रियाय नमः श्री स्वर्णाकृष्णभैरव स्वर्णाम्बिकादेव्यै नमः। त्रिपुरान्धाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। भैरवाय विद्महे हरिहर ब्रह्मात्मिकाय धीमहि एकदा प्रमोदहरि एकदैव नमानः युः तेषो साधि आनन्ददीपं दर्शयामि। போலாம்.